Namaste. A warm welcome to all the attendees of Sri Lalita Sahasranama chanting session. Hrutpurvaka Swagatam. So we will start with the Guru Vandanam and then the chanting of the Sahasranama verses, what we have till date. So today is a revision session. So we will chant the entire verses, all the verses that we have learned till yesterday. And my request to all the attendees is that please, though you are on mute, please chant along with us, though you are on mute, so that it is the also the punya phala of all of us chanting together. Gurureva gatir gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh matirasti gurau mama pahi guro. Dhyanam. Sinduraruna vigraham trinayanam manikya maulisphurat taranayaka shekharam smitamukhimapi navakshoruham panibhyamalipurnaratnachashakam raktotpalam bibhratim saumyam ratnaghatastharaktacharanam dhyayet paramambikam. Om Shri Mata Shri Maharagni Shrimad Simhasaneshwari Chidagnnikunda Sambhuta Devakarya Samudyata Buddhyadbhanu Sahasrabha Chaturbahu Samanvita Ragaswarupa Pashadhya Krodhakarankushojjvala Manorupekshukodanda Panchatanmatra Sayaka Nijaruna Prabhapura Brahmanda Mandala Champakashoka Punnaga Saugandhi Kalasatkacha Kuruvinda Manishreni Kanat Kotiramandita Ashtami Chandra Vibhraja Dalikasthala Shobhita Mukhachandra Kalankabha Mruganabhivisheshaka Vadanasmara Mangalya Gruhatorana Chillika Vaktra Lakshmi Parivaha Chalan Meenabhalochana Navachampaka Pushpabhanasa Danda Virajita Tarakanti Tiraskari Nasabharana Bhasura Kadamba Manjari Klupta Karnapura Manohara Tatanka Yugali Bhuta Tapanodupa Mandala Padmaraga Shiladasha Paribhavika Polabhuh Navavidruma Bimba Shrinyakari Raganachada Shuddha Vidyankurakara Dvija Pankti Dvayojjvala Karpura Vidika Moda Samakarshi Digantara Nija Sallapa Madhurya Vinirbatsita Kachchapi Mandasmita Prabhapura Majjat Kamesha Manasa Anakalita Sadrishya Chibuka Shri Virajita. कामेश बद्ध मांगल्य सूत्र शोभित कंधरा। कनकांगद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिंता कलोल मुक्ता फलान्विता। कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनी नाभ्यालवाल रोमालि लता फलकुचद्वयी। लक्ष्यरोमलताधारता समुन्नेय मध्यमा स्तनभारदलन्मध्यपट्टबन्धवलित्रया। अरुणारुण कौसुम्भ वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्य रशनादामभूषिता। कामेश ज्ञात सौभाग्यमार्दवोरुद्वयान्विता माणिक्यमुकुटाकार जानुद्वय विराजिता। इन्द्रगोप परिक्षिप्त स्मरतूणाभजङ्घिका गूढगुल्फा कूर्म पृष्ठ जयिष्णु प्रपदान्विता। नखदीधिति सञ्छन्न नमज्जनतमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा। सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्यशेवधिः। सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवी संस्था कदम्बवनवासिनी सुधासागर मध्यस्था कामाक्षी कामदायिनी। देवर्षिगण संघात स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्त शक्तिसेना समन्विता। संपत्करी समारूढ सिन्धुरव्रज सेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुध परिष्कृता गेयचक्ररथारूढ मन्त्रिणी परिसेविता। गिरिचक्ररथारूढ दण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्नि प्राकारमध्यगा। भण्डसैन्यवधोद्युक्त शक्ति विक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षण समुत्सुका। भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचित विषङ्गवधतोषिता। विशुक्र प्राणहरण वाराही वीर्यनन्दिता कामेश्वर मुखालोक कल्पित श्री गणेश्वरा। महागणेश निर्भिन्न विघ्न यंत्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्रवर्षिणी। कराङ्गुलि नखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका। कामेश्वरास्त्र निर्दग्ध समण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभवा। हरनेत्राग्नि संदग्ध काम सञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूप मुख पङ्कजा। कण्ठादः कटिपर्यन्त मध्यकूटस्वरूपिणी शक्तिकूटैकतापन्न कट्यधो भागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रयकलेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तडिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममताहन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। Prithvi, 5 verses from here. दुष्टदूरा दुराचार आं श्रूयते वा? पृथ्वी, विभा, श्रूयते वा? राम राम राम, श्रूयते। पृथ्वी श्रूयते वा? आमां, मह्यं श्रूयते। न श्रूयते। श्रूयते वा? Are you able to hear me? Okay, Vibha? Ram Ram Ram, श्रूयते वा? Vibha, Shivani, any of you can hear me? We are all speaking. Yes, ma'am, we can hear you. Any of the attendees, I will unmute one of you. Can you hear me? Shivani or Vibha? I can hear Prithvi Akka. Gayatri Bhagini, can you hear me? Can you speak now? Okay, am I audible now? Ram Ram Ram. Ha, Ram Ram Ram. Now it's audible, right? Was the chanting audible? Yes, ma'am, we can yes. hear you, ma'am. Okay, so whatever was chanted till now was audible, right? Yes, ma'am. You are audible throughout the class. Okay, so I think Prithvi, somehow I'm not able to hear you. Vibha and Shivani, you can start with the 5 verses each. दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथ चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा। पृथ्वी पृथ्वी Okay, Vibha, continue. पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यानध्यात्रध्येयरूपा धर्माधर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदाशिवानुग्रहदा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी। उन्मेष निमिषोत्पन्न श्रूयते वा? Continue please. श्रूयते, कंटिन्यू। उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिका सकलागमसन्दोह शुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता नारायणी नादरूपा नामरूपविवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। Prithvi. Ram Ram Ram. श्रूयते वा? श्रूयते इदानीम्। राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणीरस्या रणत्किङ्किणि मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्यातमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूतब्रह्माद्यानन्दसन्ततिः परा प्रत्यक्चितिरूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररस सम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ताव्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी। भक्तहार्दतमो भेदभानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना। धन्यवादाः पृथ्वी, धन्यवादाः विभा। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी सुभ्रूशोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। धन्यवादाः Vibha. Shivani, 10 verses from here. कालरात्र्यादिशक्त्यौघभृता स्निग्धौदनप्रिया महावीरेन्द्र वरदा राकिण्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता दामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता डाकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। Dhanyavadaha Shivani. Prithvi, 10 verses from here. Prithvi, shruyate va? Oh, she is offline. Okay, Vibha, you can continue for 10 verses from here. पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसामत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमलो कमलाकोटिसेविता कटाक्षकिङ्करी भूतकमलाकोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुः प्रभा हृदयस्थारविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। Dhanyavadaha Vibha. Shivani, 10 verses from here, please. Yes, ma'am. Darandolita dirghakshi darahasoज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या इन्दूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्त संवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्त ब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दायुगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। धन्यवादः शिवानी। पृथ्वी। Prithvi, I think there is still some problem with Prithvi's audio. अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुदा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठनिवेशितनिजाश्रिता राज्यलक्ष्मीः कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकालापरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी। Prithvi, can you try now? Ram Ram Ram. Continue from here. Utkalananda Kalika Prema Rupa Priyankari Nama Parayana Prita Nandi Vidya Nateshwari। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्तराज्यधूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक्कामरूपिणी कलानिधिः काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धाम परमाणुः परात्परा। We have learned only till 152nd verse. Okay, so I request the attendees to raise their hands for chanting. We have 15 minutes, so we can do the revision with the attendees. I'll call out the names. Vidyashri Bhagini, you are on mute. So one second, I'll just. Namaste. We can try from 141st verse. Yes. You can try this. Chitkalananda Prema Rupa Priyankari Nama Parayana Preeta Nandi Vidya Nateshwari. Tamam, dhanyavadaha Bhagini. Jai Shri Bhagini, I have unmuted you. Yes, you can chant the next verse. Mithya jagadadhisthana muktida muktirupini lasya priya layakari lajja rambhadivandita. Dhanyavadaha. Mala Bhagini, you are on self mute. Ram Ram. Yes. Ram. Ram Ram. Bhavadha vasudha vrishti paparanyadavanala daurabhagya tulavatula jaradhvantara viprabha. Here I will chant once. You can repeat after I chant. Bhavada vasudha vrishti पापारण्यदवानला। भवदा वसुधा वृष्टि पापारण्यदवानला। So here after Vrishtihi there is a Visarga and then we have the Pa. Okay, so we will chant this as Bhavada Vasudha Vrishtih Paparanyadavanala. Bhavada Vasudha Vrishtih Paparanyadavanala. Daurabhagyatulavatula. Daurabhagyatulavatula. Jaradhvantaraviprabha. Jaradhvantaraviprabha. So this dha is a Mahaprana. Jaradhvantaraviprabha. Jaradhvantaraviprabha. Dhanyavadaha bhagini. Thank you. Lalita Venki. Yes, Lalita Venki Bhagini. I have unmuted you. Okay, I can't hear you, so I will move on to the next person. Shanti Bhagini. Ram Ram Bhagini. Ram Ram Ram. Should I do 144? Yes, please. Bhagyabdhi Chandrika Bhakta Chitta Keki Ghana Ghana Roga Parvata Dambholi Mrityu Daru Kutharika. So here in the second line, Roga Parvata Dambholir Mrityu Daru Kutharika. So here Dambolir Mrityu. So there is a Refa and then we have Mrityu. Mru. Okay. Can you try again? Yes, I will. Roga Parvata Dambholir Mrityu Daru Kutharika. Dhanyavadaha Shanti Bhagini. Dhanyavada Bhagini. Second. Meena Bhagini. Meena Bhagini, you are on self-mute. Reach meenakrishna@gmail.com. Okay, I can't hear you. I'll move to the next person. Nagaratnam. Am Bhagini. Maheshwari Mahakali Mahagrasa Magashana Aparna Chandika Chanda Munda Shuranishudini. So couple of places we have to observe. I will chant once, you repeat after me. Actually, you chanted the first pada correctly. Second pada onwards, you notice. Maheshwari Mahakali Mahagrasa Mahashana. Maheshwari Mahakali Mahagrasa Magashana Aparna. One second. So here Mahagrasa. So there is a dvitvam of this ga, and this is Mahashana. It is the fifth letter of Tavarga. So ta tha da tha na. It is not na. It is na. Okay. I teach next line now. Aparna. Aparna. Chandika. Chandika. Chandamunda Suranishudini. Chandamunda Suranishudini. Dhanyavadaha Meena. Dhanyavadaha. नागरत्नं भगिनी, धन्यवादः। मीनाक्षी भगिनी, have unmuted you. Yes, you can try this one, Ksharaksharaatmika. Ksharaksharaatmika सर्वलोकेशी विश्वदारिणी त्रिवर्गदा त्रिसुभगा त्र्यम्बका त्रिगुणात्मिका। I'll just teach once, you can repeat after me. Ksharaksharaatmika. Ksharaksharaatmika. सर्वलोकेशी. सर्वलोकेशी. विश्वधारिणी. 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 Once you can chant once. त्रिवर्गदात्री. त्रिवर्गदात्री. सुभगा. सुभगा. त्र्यम्बका. त्र्यम्बका. त्रिगुणात्मिका. त्रिगुणात्मिका। धन्यवादाः मीनाक्षी भगिनी। Nandini Nair, Nandini, same verse. Yes madam, yes madam. क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्रयंबका त्रिगुणात्मिका। Okay, I'll teach once, Bhagini. You can repeat after me. Ksharaksharaatmika. Ksharaksharaatmika. Sarvalokeshi. Sarvalokeshi. Vishwadharini. Vishwadharini. Trivargadatri Subhaga. त्रिवर्गधात्री सुभगा। त्र्यंबका त्रिगुणात्मिका। त्र्यंबका त्रिगुणात्मिका। Is Tryambaka. So there is the, ra and ya here. Tryambaka त्रिगुणात्मिका। त्र्यंबका त्रिगुणात्मिका। धन्यवादाः भगिनी। Meena Bhagini, reach Meena Krishna. Have unmuted you. Can you unmute now? I cannot. Okay, let me try again. I'm not able to unmute you now, Bhagini. So I'll move to the next person. NVSP 2003. I am seeing the name as NVSP 2000. Yes. Ram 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 Bhagini. Ram Ram Ram. 147. Right? Yes. Swarga pavargada shuddha japa pushpa nibha kritihi ojovati dhyutidhara yajna rupa priyavrata. Uttamam. Dhanyavadaha. Thank you. Lalita Venki Bhagini. You can tell this. Yes, ma'am. 148th verse. Yes, ma'am. Durharadhya durhadarsha phathali kusuma priya mahati meru nilaya mandhara kusuma priya. Okay. So here Patali Kusuma Priya. So all the words in this pada, in this name is Alpa Prana only. Patali Kusuma Priya. Okay. And in the last pada, Mandara Kusuma Priya. So the is an Alpa Prana. Again, there is no Mahaprana at all in the second line. Only Mahaprana letters are here. Dha and Dha, which is coming, and then we have the Shanmukha Sha. So can you try once again? Yes, ma'am. Yes. Start from first. दुराराध्या दुरादर्शा पाठली कुसुमप्रिया महती मेरुनिलया मन्दरा कुसुमप्रिया Mandara Kusumapriya. Mom, can I try once again, Mom? Yes. Thank you, Mom. दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया. Chant again Mandara Kusumapriya. Mandara Kusumapriya. So this is the, you know, Alpa Prana. Mandara Kusumapriya. You are chanting it as dha. Mandara Kusumapriya. Can you try now? Only this pada. Yes, ma'am. Mandara Kusumapriya. No, there is no Mandara is not there. Mandara. Say da. Just say da. Da. No, da. Da. Yes, Mandara Kusumapriya. You should not tell this as, chant this as Mandara. No. Mandara Kusumapriya. Mandara Kusumapriya. Mandara Kusumapriya. Okay, first time you chanted it correctly. Second time again you made it as dha. Okay, so remember this is Alpa Pranada. Okay. Ma'am, and my name is Bhagyashree, ma'am. I have joined in my grandma's school. My grandma name is Lalita. Oh. Okay, okay, fine. What is your name? Bhagyashree, ma'am. Bhagyashree. Okay, yes. Bhagyashree. Huh. So keep in mind where Alpa Prana comes and Mahaprana comes. Okay. Dhanyavadaha, Bhagyashree. Yes, ma'am. Dhanyavadaha, ma'am. Okay. What is the time? Okay, last person for the day, Parvati Bhagini. Namaste, Bhagini. Namaste. Virarathya Virat Rupa Viraja Vishwato Mukhi Pratyagrupa Parakasha Pranadha Pranarupini. Second line. Listen once how I'm chanting. Pratyagrupa Parakasha Pranada Pranarupini. Can you try now? Yes. Pratyagrupa Parakasha Pranada Pranarupini. Dhanyavadaha, Bhagini. Dhanyavadaha. So, one more person. Padmini Bhagini. I've unmuted you. Email ID says free notice. Ram Ram Ram. Can you try? Can you try this, Bhagini, 150th? Sure. Martanda Bhairavaradhya Mantrini Nyastarajyadhuh Tripureshi Jayatsena Nistraigunya Parapara. Right. So first line, just observe once when I'm chanting. Listen once. Martanda Bhairavaradhya Mantrini Nyastarajyadhuh. So there are three Mahapranaksharas, Bha, Dha and Dhu, and then Visarga. Can you try now once again? Sure. Martanda Bhairavaradhya Mantrini Nyastarajyadhuh. Continue. Tripureshi Jayatsena Nistraigunya Parapara. Tamam. Dhanyavadaha, Padmini Bhagini. So we'll stop here today. Sarvamangalamangalye Shive Sarvarthasadhike Sharanye Tryambake Devi Narayani Namostute. Ram Ram Ram. So we'll meet tomorrow again at 6:30 p.m. IST. Dhanyavadaha.